दक्षिणास्य समारंभा शंकराचार्य मध्यमा अस्मदाचार्य पर्यंता स्मर्या गुरु परंपरा श्रुति स्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शंकरं लोकशंकरं शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। परिज्ञानाश्रम श्रीगुरुशङ्कर परिज्ञानाश्रम शङ्कर सद्गुरु केशव आनंद परिज्ञान गुरु सद्यो जात शंकर सद्गुरु गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। जयति जयति गीर्वाणी सरस्वती सुरसवती जयति जयति गीर्वाणी सरस्वती सुरसवती सारस्वत जनमोहिनी संस्कृत सुविलासिनी सारस्वत जनमोहिनी संस्कृत सुविलासिनी जयति जयति गीर्वाणी सरस्वती सुरसवती स्वत जनमोहिनी संस्कृत सुविलासिनी परा पश्यन्ति रूपिणी मध्यमा सावैखरी परा पश्यन्ति रूपिणी मध्यमा सावैखरी व्यञ्जना स्वररञ्जनी अक्षमाला विमर्शिनी व्यञ्जना स्वररञ्जनी अक्षमाला विमर्शिनी जयति जयति गीर्वाणी सरस्वती सुरसवती सारस्वत जनमोहिनी संस्कृत सुविलासिनी वाक्शास्त्र निवासिनी ज्ञान मोक्ष प्रदायिनी वाक्शास्त्र निवासिनी ज्ञान मोक्ष प्रदायिनी ज्ञान प्रिय आराध्य देवी सारस्वत जन स्वामिनी ज्ञान प्रिय आराध्य देवी सारस्वत जन स्वामिनी
जयति जयति गीर्वाणी सरस्वती सुरसवती सारस्वत जनमोहिनी संस्कृत सुविलासिनी सारस्वत जनमोहिनी संस्कृत सुविलासिनी सारस्वत जनमोहिनी संस्कृत सुविलासिनी। सर्वेभ्यः तानि पत्राणि न प्राप्तानि इति चिन्तयामि, न प्राप्तवन्तः, तस्मात् अत्यन्तं सुलभम् अस्ति, अतः पाठयामि, अनुगायन्तु। अन्यत् गीतं संघटिता वयमिह यामा राष्ट्रसमर्चां करवाम संघटिता वयमिह याम राष्ट्रसमर्चां करवाम न कमपि भेदं गणयामा अनुपमस्नेहं वितरामा न कमपि भेदं गणयामा अनुपमस्नेहं वितरामा स्यादपि कष्टशतं सततं क्रियते कार्यमिदं नियतं कार्यमिदं नियतं क्रियते कार्यमिदं नियतं संघटिता वयमिह यामा राष्ट्रसमर्चां करवाम आशापाशशतैर्युक्तान् ध्येयामृततो दूरगतान् आशापाशशतैर्युक्तान् ध्येयामृततो दूरगतान् सुप्तान् बन्धून् जागरयाम राष्ट्रसुकर्मसु लगयाम राष्ट्रसुकर्मसु लगयाम संघटिता वयमिह याम राष्ट्रसमर्चां करवाम भारतमस्माकं जननी स्वर्गादपि यागरीयसी
भारतमस्माकं जननी स्वर्गादपि या गरीयसी विश्वगुरुं तां करवामा जन्म सफलतां विन्दाम जन्म सफलतां विन्दाम संघटिता वयमिह यामा राष्ट्रसमर्चां करवाम राष्ट्रसमर्चां करवाम राष्ट्रसमर्चा इति एकः शब्दः अस्ति। अर्चा एव अर्चनं, राष्ट्रस्य अर्चनं, पूजा इत्यर्थः केवलं। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। द्वितीयदिनस्य पाठनस्य प्रारम्भं कुर्मः इदानीं। ह्यः यत् पाठितं किञ्चित् स्मर्यते वा? द्वितीयसर्गः पञ्चमसर्गे द्वितीयश्लोको वा? प्रथमसर्गे द्वितीयश्लोकः समानसीं पुनः वक्तव्यमिति वा? अर्थः वक्तव्यः इति। अस्तु नाम समीचीनं। समानसीं मेरुसखः पितॄणां कन्यां कुलस्य स्थितये स्थितिज्ञः मेनां मुनीनामपि माननीयाम् आत्मानुरूपां विधिनोपयेमे। किञ्चित् वदामि तावदेव। सः नाम कः? हिमालयः। सः हिमालयः काञ्चित् कन्यां परिणीतवान्। विधिना उपयेमे, उपयेमे नाम परिणयं कृतवान्, विवाहं कृतवान्, ऊढवान् सः। काम् ऊढवान् इति चेत् पितॄणां मानसीं कन्यां, पितृदेवताः इति वदामः किल, तेषां पितॄणां मानसकन्या काचित्, इत्युक्ते मनसः सकाशात् जाता। नारदः ब्रह्ममानसपुत्रः इति कथ्यते। एवं पितॄणां मानसी कन्या काचिदस्ति। सा का इति चेत् मेना। तां मेनाम् एषः हिमालयः उपयेमे, परिणीतवान्। किमर्थमिति चेत् कुलस्य स्थितये, तस्य कुलस्य वंशस्य स्थितिः भवेत्, अग्रेपि मम वंशः अनुवर्तेत, तया बुद्ध्या सः तां परिणीतवान्। किमर्थं सः स्थितिज्ञः हिमालयः? स्थितिज्ञः नाम मर्यादाभिज्ञः। कुलस्य मर्यादा कीदृशी तत्सर्वं सम्यक् जानाति। गृहस्थाश्रमः स्वीकरणीयः, तां मर्यादां सः सम्यक् जानाति। तादृशः हिमालयः, स्थितिज्ञः हिमालयः। मेनां, कीदृशी मेना इति चेत् मुनीनामपि माननीया। मुनयः सर्वेपि, ऋषयः सर्वेपि तस्याः विषये गौरवं प्रदर्शयन्ति स्म। मुनीनामपि माननीया, गौरवार्ह, तादृशी मेनां सः। तथैव सा आत्मानुरूपा अस्ति। सर्वदृष्ट्यापि स्वस्य निमित्तम् अत्यन्तं योग्या अस्ति। आत्मनः अनुरूपा अस्ति मेना। अतः आत्मानुरूपां तां मेनां हिमालयः विधिना, तदपि अत्यन्तं क्रमेण, विधिना, व्यवस्था यथा अस्ति तेनैव प्रकारेण विधिना एव सः उपयेमे, परिणीतवान्। अद्यतनं पाठं पश्यामः तर्हि। तत्र पार्वती अन्ततो गत्वा निर्णयं कृतवती किमिति चेत् अहं तपसे वनं गच्छामि इति निर्णयं कृतवती आसीत्। तदर्थं सा आसन्नसखीमुखेन, समीपे ये सख्यौ आस्तां तयोः मुखेन पितरं प्रार्थितवती। पितरम् उद्दिश्य सा
प्रार्थनापत्रं प्रेषितवती अस्ति, गन्तव्यम् इति प्रार्थनापत्रं प्रेषितवती नाम प्रार्थितवती तात्पर्यं। किमिति चेत् अरण्यनिवासम् आत्मनः, अहम् अरण्ये निवासं करिष्यामि। कियत्पर्यन्तमिति चेत् फलोदयान्ताय तपस्समाधये, यावत्पर्यन्तं फलस्य उत्पत्तिः न भवति तावत्पर्यन्तं फलान्ताय तादृशतपस्समाधिं कर्तुं तपस्समाधये सा अरण्यवासं पितरम् अयाचत। स्वस्य अरण्यवासं सा पितरं याचितवती। द्विकर्मकं भक्तः देवं वरं याचति अथवा याचते, यथा अस्ति तथा पितरं स्वस्य अरण्यवासं सा याचितवती। अयाचत अरण्यवासं पितरं याचितवती। तत्समाप्तमस्ति। ततः अग्रे अद्य अथानुरूपाभिनिवेशतोषिणा कृताभ्यनुज्ञा गुरुणा गरीयसा प्रजासु पश्चात् प्रथितं तदाख्यया जगाम गौरी शिखरं शिखण्डिमत्। अथानुरूपाभिनिवेशतोषिणा कृताभ्यनुज्ञा गुरुणा गरीयसा प्रजासु पश्चात् प्रथितं तदाख्यया जगाम गौरी शिखरं शिखण्डिमत्। किं नास्ति? ओ हाँ, शिखरम् इत्यत्र शकारस्य लेखने एका रेखायाः न्यूनता अस्ति, शिखरम् इति भवेत्, एकः मुद्रणदोषः अस्ति तत्र। अथ नाम पार्वती यदा एवम् अप्लिकेशन् प्रेषितवती, प्रार्थनापत्रं प्रेषितवती, सखीद्वारा प्रार्थनां यदा कृतवती, पितुः कोपः आगतः वा इति चेत् सः अनुरूप अभिनिवेशतोषी अस्ति। पार्वती इदानीं तस्याः यः अभिनिवेशः अस्ति, अभिनिवेशः नाम आग्रहः, अनुरोधः, तस्याः आग्रहः अस्ति। किमिति? मया गन्तव्यमेव, शिवः तोषणीयः एव, तपः आचरणीयमेव इति तस्याः मनसि आग्रहः, अनुरोधः, अभिनिवेशः अस्ति। स च अभिनिवेशः अनुरूपः अस्ति। पार्वत्याः योग्यः एव सः अभिनिवेशः, नाम अनुरूपः अस्ति, योग्यः एव। पार्वती एवम् इच्छति चेत् तत्र अनौचित्यं किमपि नास्ति। अतः आत्मानुरूप अनुरूप अभिनिवेशेन सः पिता तुष्टः अभवत्। सः आत्मानुरूप अभिनिवेशतोषी अस्ति, अभिनिवेशेन सः तुष्यति, तादृशः अस्ति। तथा तादृशेन आत्माभिनिवेशतोषिणा गुरुणा, गुरुः नाम अत्र पिता इत्यर्थः, गुरुणा हिमालयेन। कीदृशः गुरुः इति चेत् सः गरीयान् गुरुः। गरीयान् नाम पूज्यतमः, पूज्यतमेन हिमालयेन कृताभ्यनुज्ञा स अनुमतिं कृतवान्, अनुमतिं दत्तवान्, गन्तुमर्हति इति उक्तवान्। एवं प्राप्तानुमतिः सा पार्वती। कृताभ्यनुज्ञा, केन कृताभ्यनुज्ञा? गुरुणा। कीदृशेन गुरुणा इति चेत् गरीयसा गुरुणा। तथैव अनुरूपाभिनिवेशतोषिणा गरीयसा गुरुणा कृताभ्यनुज्ञा पार्वती। तदनन्तरम् एकं शिखण्डिमत् गतवती। शिखण्डिमत् नाम पर्वतं गतवती इत्यर्थः। शिखण्डं नाम शिखरम् इति वदामः। शिखरं यस्य अस्ति तादृशं पर्वतं शिखण्डिमत् सा गतवती अस्ति। तस्य पर्वतस्य नाम किमिति चेत् इदानीं यत्किमपि भवतु नाम, इदानीं किं नाम इति न वदति कविः। पश्चात् अनन्तरं पार्वती तत्र गत्वा स्थित्वा तपः आचरितवती, तदनन्तरं जनानां कथने तद् शिखरं गौरीशिखरम् इति प्रसिद्धम् अभवत्। तस्याः नाम्ना एव प्रसिद्धं यदभवत् तत् प्रजासु पश्चात् तदाख्यया प्रसिद्धं। प्रजासु नाम प्रजानां मध्ये,
पश्चात् नाम अनन्तरकाले पार्वती गत्वा तपः आचरितवती, शिवः प्रत्यक्षः अभवत्, सर्वस्य अनन्तरं पश्चात् प्रजासु यत् शिखरं तन्नाम्ना एव प्रख्यातम् अभवत्। तदाख्यया तन्नाम्ना नाम गौर्याः नाम्ना एव गौरीशिखरम् इति यद् प्रसिद्धम् अभवत् तद् शिखण्डिमत् सा गतवती जगाम। तर्हि अन्वयः अथ अनुरूपाभिनिवेशतोषिणा गरीयसा गुरुणा कृताभ्यनुज्ञा प्राप्तानुज्ञा इति तात्पर्यम्। कृताभ्यनुज्ञा पश्चात् प्रजासु तदाख्यया प्रसिद्धं गौरीशिखरं शिखण्डिमत् सा जगाम। अन्वयः एवं प्रसिद्धं प्रजासु तदाख्यया प्रथितं, प्रजानां मध्ये तस्याः नाम्ना एव प्रसिद्धं यदस्ति, गौरीशिखरं यदस्ति तादृशं शिखण्डिमत् सा जगाम। पुनः एकवारम् अन्वयं वदामि। अथ अनुरूपाभिनिवेशतोषिणा गरीयसा गुरुणा कृताभ्यनुज्ञा पश्चात् प्रजासु तदाख्यया प्रथितं गौरीशिखरं शिखण्डिमत् जगाम। पार्वती गतवती। सर्वे शब्दाः ज्ञायन्ते? अथ अथानुरूपाभिनिवेशतोषिणा कृताभ्यनुज्ञा गुरुणा गरीयसा प्रजासु पश्चात् प्रथितं तदाख्यया जगाम गौरी शिखरं शिखण्डिमत्। विमुच्य साहारमहार्य निश्चया विलोलयष्टि प्रविलुप्तचन्दनं बबन्ध बालारुणबभ्रुवल्कलम् पयोधरोत्सेध विशीर्ण संहति। अस्मिन् पद्ये दीर्घशब्दद्वयस्य अर्थकथने ममापि किञ्चित् कष्टमस्ति, अतः अहम् एतस्य श्लोकस्य तात्पर्यं केवलं वदामि। एकं तु अनन्तरं सा आहार्यनिश्चया नाम अनिवार्यनिश्चया, निवारयितुमेव न शक्यते तादृशनिश्चयः तस्य अस्ति। इदानीमहं तपः निमित्तं गच्छामि इति निश्चयं कृतवती अस्ति, परिहर्तुं शक्यते वा? मास्तु, मा गच्छतु, ऊ मा इति माता बहुवारम् उक्तवती, किन्तु सा तथापि न श्रुतवती एव। अतः सा आहार्यनिश्चया, अनिवार्यनिश्चया, यस्याः निश्चयः अनिवार्यः, निवारयितुमेव न शक्यते, तादृशी सा आहार्यनिश्चया पार्वती हारं विमुच्य। राजकुमारी खलु, एतावत्पर्यन्तं सा हारं धृतवती आसीत्, हारं सा विमुक्तवती, त्यक्तवती अस्ति। हारं विमुच्य अनन्तरं बालारुणबभ्रुवल्कलं बबन्ध। हारादिकं यदस्ति अलङ्कारसाधनं तत्सर्वं परित्यज्य सा अनन्तरं वल्कलं बबन्ध। वल्कलं सन्यासिनः धरन्ति किल, तादृशं वस्त्रं यदस्ति तादृशं वल्कलं सा बबन्ध, धृतवती। कीदृशमस्ति इति चेत् बालारुणबभ्रु, बालसूर्यः यथा अस्ति तादृशकपिलवर्णयुक्तं। कपिलवर्णः किं वक्तव्यं? किं सन्यासिनां वस्त्रमस्ति किल, तदेव वस्त्रं कपिलवर्णम् इति, काषायवर्णं। तादृशं बालारुणबभ्रु, बालसूर्यवत् कषायवर्णोपेतं वल्कलं सा धृतवती। बालारुणबभ्रु, बभ्रु नाम पिशङ्गं, कपिलं, कपिलवर्णयुक्तम् इत्युच्यते किल, तदेव पिशङ्गं, काषायवर्णम् इत्यर्थः। तादृशं वस्त्रं सा धृतवती। तद् विशेषणद्वयं,
ವಿಲೋಲಯಷ್ಟಿ ಪ್ರವಿಲುಪ್ತ ಚಂದನಂ ಪಯೋಧರೋತ್ಸೇದ ವಿಶೀರ್ಣ ಸಂಹತಿ ಇತ್ಯಸ್ಯ ಕಥನೆ ಕಿಂಚಿತ್ ಕಷ್ಟಮಸ್ತಿ ಮಮ ಅತಃ ತದ್ದೇಯಂ ತ್ಯಜಾಮಿ ಕದಾಚಿತ್ ವದಿಷ್ಯಾಮಿ ಅಗ್ರೆ. ಅನಂತರಂ ಮಹಾರ್ಹ ಇತ್ಯುಕ್ತೆ ಕಿಮಪಿ ಯಾವತ್ಪರ್ಯಂತಂ ಮಯಾ ಸ್ಪಷ್ಟತೆಯ ನ ಬುಧ್ಯತೆ ತಾವತ್ ಕಥನೆ ಮಮ ಕಷ್ಟಮಸ್ತಿ. मम स्पष्टमस्ति चेत् अहं सम्यक् बोधयितुं शक्नोमि. मम एव किञ्चित् अस्पष्टता अस्ति चेत् अहं विवरीतुं कष्टम् अनुभवामि. न एवम् इति किञ्चित् यत्किञ्चित् अन्यत् वदामि चेत् ममापि सन्तोषः न भवति. अतः तत् किञ्चित् अग्रे शक्यं चेत् वदिष्यामि. अनन्तरं महार्हशय्या परिवर्तनच्युतैः स्वकेशपुष्पैरपि यास्मदूयते अशेतसा बाहुलतोपधायिनी निषेदुषी स्थण्डिल एव केवले. महार्हशय्या परिवर्तनच्युतैः स्वकेशपुष्पैरपि या स्म दूयते अशेत सा बाहुलतोपधायिनी निषेदुषी स्थण्डिले एव केवले. हिमालयः पर्वतानां सर्वेषां राजा अस्ति इत्युक्ते चक्रवर्ती सः. तस्य पुत्री अस्ति पार्वती. अतः सा पूर्वं कुत्र शयनं करोति स्म? तस्याः अंतःपुरे शय्या कीदृशी भवति इति चेत् महार्हशय्या. महार नाम महार्घ, अत्यन्तमूल्यवती शय्या. तस्याः शय्यायाः मूल्यमेव अत्यधिकं भवति. यानि शय्याः अपि भवन्ति किल, किं वदति स्लीप् वेल् वा किमपि लभ्यते किल, तादृशं सर्वम् अत्यन्तं मूल्यमस्ति. तादृशम् अतीव महार्हशय्या, अतिमूल्यवती शय्या, मूल्यवान् तल्पः भवति. तत्र पुनः पुनः यदा परिवर्तनं करोति, निद्रा यदि नागच्छति किञ्चित् पार्श्वविपर्ययं कुर्मः तत् परिवर्तनम् इति कथ्यते. एवं परिवर्तनसमये पुष्पाणि धृतवती भवति चेत् तानि पुष्पाणि अधः पतितानि भवन्ति. धृतानि पुष्पाणि शय्यायां पतितानि भवन्ति. महार्हशय्यायां परिवर्तनं यदा करोति तदा पुष्पाणि शिरसः सकाशात् च्युतानि शय्यायां भवन्ति स्म. पार्वती कीदृशी कोमलगात्री इति चेत् एवं च्युतानि पुष्पाणि अपि तस्याः पीडां जनयन्ति स्म. या तादृशच्युतैः पुष्पैरपि पूर्वं दूयते स्म. पुष्पस्य स्पर्शः भवति चेत् यस्य कस्यापि पीडा भवति वा? पार्वत्याः पीडा भवति स्म इत्युक्ते सा अत्यन्तं सुकोमला आसीत्. तादृशी कोमलगात्री आसीत् पार्वती. या एवम् आसीत् नाम महार्हशय्या परिवर्तनच्युतैः स्वकेशपुष्पैः, स्वकेशात् पतितानि पुष्पाणि सन्ति किल, तैः पुष्पैरपि या दूयते स्म, या दुःखम् अनुभवति स्म, वेदनाम् अनुभवति स्म, सा एव पार्वती इदानीं कुत्र गतवती अस्ति? गौरीशिखरं गतवती अस्ति. तत्र शयनं कर्तुम् इच्छति, शय्या नास्ति तत्र. शय्या दूरे त्यज्यतां. किञ्चित् उपधानम्, उपधानं भवति किल, शिरसः अधः स्थापयामः, उपधानं पश्यति, उपधानमपि नास्ति. इदानीं किम् उपधानम् इति चेत् सा बाहुलतोपधायिनी. बाहुलता, लता सदृशः बाहुः अस्ति किल, सः बाहुः एव इदानीम् उपधानम्, उपधानं कृतवती अस्ति. बाहुलतोपधायिनी अस्ति. सा केवले स्थण्डिले एव निषेदुषी. स्थण्डिलं भूमिः इत्यर्थः. स्थण्डिले एव, भूमौ एव सा निषेदुषी उपविष्टवती. भूमौ एव उपविशति स्म. उपधानरूपेण किं स्थापयति स्म इति चेत् केवलं स्वबाहु, बाहुमेव, कीदृशं लतासदृशं बाहुमेव स्थापयित्वा सा करोति स्म. तन्नाम पार्वत्याः दृढनिर्णयः कीदृशः अस्ति. या अत्यन्तं सुखेन परिवृद्धा आसीत्,
सा स्वकेशच्युतैः पुष्पैः अपि या दुःखम् अनुभवति स्म सा इदानीम् अरण्यमध्ये स्थण्डिलशायिनी भूत्वा तदपि बाहुलतोपधायिनी भूत्वा सा तत्र स्थितवती. उपधायिनी उपधानं कन्नडभाषायां दिम्बु पिल्लो तदेव बाहुलता एव उपधानं कृतवती. तादृशी बाहुलतोपधायिनी सती सा तत्र स्थण्डिले एव स्थण्डिले भूमौ केवले स्थण्डिले केवल भूमौ इत्युक्ते सामान्यतल्पोऽपि नास्ति तादृशभूमौ अपि सा इदानीं निषेदुषी उपविष्टा आसीत्. स्थितवती शयनं कृतवती उपविष्टा सर्वं तथा कृतवती इत्यर्थः. अन्वयः महार्हशय्या परिवर्तनच्युतैः स्वकेशपुष्पैः अपि या दूयते स्म सा पार्वती इदानीं बाहुलतोपधायिनी सती अशेत. कुत्र इति चेत् केवले स्थण्डिले एव निषेदुषी सा अशेष. एवम् उपविश्य सा शयनं कृतवती. अशेत शयनं कृतवती. निषेदुषी उपविष्टा सती. रघुवंशं स्मरन्ति वा? स्थितस्थितामुच्चलितः प्रयातां निषेदुषीमासनबन्धधीरः. दिलीपः धेन्वाः सेवनं कथं कृतवान् इति चेत् यदा नन्दिनी तिष्ठति एषोऽपि तिष्ठति. स्थितः स्थिताम् उच्चलितः प्रयातां यदा सा चलति चेत् एषोऽपि पृष्ठतः गच्छति. तथैव जलं यदा गृह्णाति एषोऽपि जलं गृह्णाति. तदा निषेदुषीम् आसनबन्धधीरः. यदा कदाचित् सा धेनुः निषीदति नाम उपविशति चेत् एषोऽपि उपविशति दिलीपः. तथा सेवां कृतवान्. तत्र निषेदुषी शब्दः आगतः अस्ति. कालिदासस्य काव्यद्वयं पार्श्वे पार्श्वे स्थापयित्वा कदाचित् अध्ययनं कुर्मः चेत् बहवः प्रयोगाः रघुवंशे यथा कृताः सन्ति तथैव अत्रापि कृताः दृश्यन्ते. ते एव शब्दाः खलु. बहवः शब्दाः रिपीटेड् इव इत्युक्ते पुनः पुनरावृत्ताः इव दृश्यन्ते. सो एवं निषेदुषी सा अशेत. पुनः अन्वयम् एकवारं वदामि. महार्हशय्या परिवर्तनच्युतैः स्वकेशपुष्पैः अपि या दूयते स्म सा पार्वती लतोपधायिनी सती केवले स्थण्डिले एव निषेदुषी अशेत. सर्वे शब्दाः ज्ञाताः वा? पठामः तर्हि. महार्हशय्या परिवर्तनच्युतैः स्वकेशपुष्पैरपि या स्म दूयते अशेत सा बाहुलतोपधायिनी निषेदुषी स्थण्डिल एव केवले अतन्द्रिता सा स्वयमेव वृक्षकान् घटस्तनप्रस्रवणैर्व्यवर्धयत् गुहोऽपि येषां प्रथमाप्तजन्मनां न पुत्रवात्सल्यमपाकरिष्यति. अतन्द्रिता सा स्वयं एव वृक्षकान् घटस्तनप्रस्रवणैः व्यवर्धयत्. गुहः अपि येषां प्रथमाप्तजन्मनां न पुत्रवात्सल्यम् अपाकरिष्यति. तपः तु आचरन्ती आसीत् पार्वती. अन्यत् किं कार्यं कृतवती इति चेत् तत् केवलं न, सा किञ्चित् गार्डनिङ्ग् अपि कृतवती इति. सा सस्यानाम् अभिवर्धनमपि सा कृतवती अस्ति. अतः सा वृक्षकान्, अल्पः वृक्षः वृक्षकः इति कथ्यते. अल्पार्थे कप्रत्ययः इति कथ्यते. वृक्षः अस्ति महान् वृक्षः, अल्पः वृक्षः वृक्षकः इति कथ्यते.
वृक्षकान् सा घटस्तन प्रस्रवणैः, प्रस्रवणं क्षीरधारा, तादृश प्रस्रवणैः धाराभिः, कीदृशधाराभिः इति चेत् घटस्तन प्रस्रवणैः, घटं गृह्णाति सः घटः एव स्तनः, तादृश क्षीरधारया घटस्तन प्रस्रवणैः सा वृक्षकान् अतन्द्रिता सति व्यवर्धयत्। किञ्चिदपि तद्विषये तन्द्रा नास्ति, आलस्यं नास्ति। तन्द्रा इत्युक्ते ज्ञायते किल, प्रातःकाले प्रथमकालांशे पाठसमये एवं मध्ये कदाचित् एवं भवति, सा तन्द्रा इति कथ्यते। निद्रायाः पूर्वतनः भागः यः अस्ति तन्द्रा इति कथ्यते। इदानीं सा किञ्चिदपि तन्द्रिता अभूत्वा, इत्युक्ते अत्यन्तं जागरूकतया इत्यर्थः। अतन्द्रिता सती सा स्वयमेव वृक्षकान्, इत्युक्ते सख्यौ आस्तां, सख्यौ कार्येन नियोजयति, जलसेचनं कुरुताम् अहं तपः करोमि इति न वदति सा, स्वयमेव तत् कार्यं कुर्वती। वृक्षकान् घटस्तन प्रस्रवणैः व्यवर्धयत्। तदनन्तरकाले तपः आचरितवती, अनन्तरम् ईश्वरस्य मेलनम् अभवत्, तयोः विवाहः अभवत्, अनन्तरं तयोः पुत्रः उत्पन्नः, कः? स्कन्दः उत्पन्नः अभवत्। स्कन्दस्यैव अन्यत् नाम गुहः इति, सेनानीरग्निभूर्गुहः इति अमरकोशे अस्ति। सः गुहः यः अस्ति, सः गुहः अपि प्रथमाप्तजन्मनां तेषां पुत्रवात्सल्यं न अपाकरिष्यति। पार्वत्याः गुहः अनन्तरकाले पुत्ररूपेण जातः। इदानीम् आरम्भे तस्याः पुत्राः के इति चेत् एते वृक्षकाः एव तस्याः पुत्राः। अतः अनन्तरं जातः स्कन्दः अपि पार्वत्याः वृक्षेषु पुत्रवात्सल्यं यदासीत् तद् दूरीकर्तुं सः न शक्तः। इत्युक्ते स्कन्दस्य जननानन्तरमपि पार्वती एतेषु पुत्रेषु तथैव स्निह्यति स्म, एतेषु वृक्षकेषु अपि। अतः गुहः अपि स्कन्दः अपि येषां प्रथमाप्तजन्मनां, ते एव खलु प्रथमं जन्म प्राप्तवन्तः, वृक्षान् प्रथमम् आरोपितवती, ते वृक्षकाः एव प्रथमं जन्म आप्तवन्तः। अतः प्रथमाप्तजन्मनां तेषां वृक्षकाणां पुत्रवात्सल्यं यदस्ति, पार्वत्याः पुत्रवात्सल्यं तद् स्कन्दोऽपि दूरीकर्तुं न शक्नोति, स्कन्दः अपि न अपाकरिष्यति। तादृशं वात्सल्यं सा वृक्षकेषु प्रदर्शितवती। अन्वयः अतन्द्रिता सती सा स्वयमेव वृक्षकान् घटस्तन प्रस्रवणैः व्यवर्धयत्। येषां वृक्षकाणां प्रथमाप्तजन्मनां, येषां प्रथमाप्तजन्मनां पूर्वमेव जन्म प्राप्तवतां प्रथमाप्तजन्मनां येषां वृक्षकाणां पुत्रवात्सल्यं गुहः अपि न अपाकरिष्यति, स्कन्दः अपि न दूरीकरिष्यति। इत्युक्ते अग्रे स्कन्दस्य जन्म यद् भविष्यति तदनन्तरमपि सः अपि पार्वत्याः पुत्रवात्सल्यं दूरीकर्तुं न शक्नोति। तादृशं प्रेम तस्याः आसीत् तेषु वृक्षकेषु। अन्वयः ज्ञातो वा? वक्तव्यं पुनः? ज्ञातं। तर्हि अतन्द्रिता सा स्वयमेव वृक्षकान् घटस्तन प्रस्रवणैर्व्यवर्धयत्। गुहोऽपि येषां प्रथमाप्तजन्मनां न पुत्रवात्सल्यमपाकरिष्यति। कृताभिषेकां हुतजातवेदसं त्वगुत्तरासङ्गवतीम् अधीतिनीं दिदृक्षवस्तां ऋषयोऽभ्युपागमन् न धर्मवृद्धेषु वयः समीक्ष्यते।
कृताभिषेकां हुतजातवेदसं त्वगुत्तरासंगवतीम् अधीतिनीं दिदृक्षवः तां ऋषयः अभ्युपागमन् न धर्मवृद्धेषु वयः समीक्ष्यते. वाक्यद्वयमस्ति अत्र. सा पार्वती प्रतिदिनम् अभिषेकं करोति स्म. प्रतिदिनं शिवलिङ्गस्य अर्चनं वा अभिषेकादिकं सर्वं करोति स्म. अतः प्रतिदिनं सा कृताभिषेका भवति स्म. कृतः अभिषेकः यया सा कृताभिषेका, सा कृताभिषेका, प्रतिदिनम् अभिषेकं कृतवतीं तादृशीं. हुतजातवेदसं, जातवेदाः अग्निः, प्रतिदिनमपि सा अग्नेः हवनं करोति स्म. अतः सा हुतजातवेदाः अस्ति. हुतः जातवेदाः यया सा, हुतजातवेदाः, हुतजातवेदस्य शब्दः इत्युक्ते यया अग्नेः हवनं कृतमस्ति सा पार्वती. हुतजातवेदा सा अस्ति. तथैव त्वगुत्तरासंग, त्वगुत्तरासंगवती, उत्तरासंगरूपेण, उत्तरासंगः नाम उत्तरीयं, सा उत्तरीयरूपेण किं धरति, किं धरति स्म इति चेत् त्वगेव धरति स्म, वल्कलमेव धरति स्म. वल्कलवस्त्रमेव उत्तरीयरूपेण धृतवतीं पार्वतीं. त्वगुत्तरासंगवतीम्, उत्तरासंगशब्दस्य उत्तरीयम् इत्यर्थः. तादृशं त्वगुत्तरासंगवतीं. तथैव अधीतिनीम्, अधीतं नाम अध्ययनम्, अधीतम् अस्य अस्ति इति अधीति. पुरुषः चेत् अधीति भवति, स्त्री चेत् अधीतिनी. अधीतम् अस्याः अस्ति इति अधीतिनी. वेदाधीति अस्ति इति वदामः. वेदाध्ययनं यः कृतवान् अस्ति अयं जनः वेदाधीति, वेदस्य अध्ययनं कृतवान् अस्ति इति. एवं पार्वती अधीतिनी अस्ति, अध्ययनं कृतवती अस्ति. तादृशीम् अधीतिनीम् एतादृशीं पार्वतीं दिदृक्षवः, द्रष्टुम् इच्छुकाः ऋषयः अभ्युपागमन्. नाम पार्वती हिमालये एवं प्रकारेण तपः आचरन्ती अस्ति. सा प्रतिदिनम् अभिषेकं करोति, प्रतिदिनं सा अग्नौ हवनं करोति, अनन्तरं सा प्रतिदिनम् अध्ययनं करोति. एषा वार्ता सर्वत्र प्रसृता अभवत्. अतः ऋषयः ये आसन् तत्र हिमालये पार्श्वे निवसन्तः ते सर्वेपि पार्वतीं द्रष्टुमिष्टवन्तः. एतादृशी काचिदस्ति, द्रष्टव्या इति कृत्वा दिदृक्षवः ते सर्वेपि तत्र अभ्युपागमन्, आगतवन्तः. पार्वतीं द्रष्टुम् आगतवन्तः सर्वेपि ऋषयः. किमिदं ऋषयः कीदृशाः इति चेत् महात्मानः, बहूनि वर्षाणि तपः आचरितवन्तः, वृद्धाः स्युः. ते सर्वेपि पार्वतीम्, एतां बालिकां, युवतीं द्रष्टुं कथम् आगतवन्तः इति चेत् कालिदासः एकं वाक्यं सुन्दरं योजयति. न धर्मवृद्धेषु वयः समीक्ष्यते. पार्वत्याः वयः यद्यपि अल्पमस्ति किन्तु सा इदानीं धर्मवृद्धा अस्ति. वयोवृद्धा नास्ति, सा धर्मवृद्धा अस्ति. अतः धर्मवृद्धेषु वयः न समीक्ष्यते. तेषां विषये वयसः परिगणना न करणीया. ऋषयः चिन्तितवन्तः धर्माचरणं यदस्ति तस्मिन् कर्मणि, धर्माचरणे तु पार्वती वृद्धा एव अस्ति. यद्यपि वयसा सा अल्पा अस्ति किन्तु सा पूर्वमुक्तमस्ति, प्रतिदिनम् अभिषेकं करोति, प्रतिदिनम् अग्नौ हवनं करोति, प्रतिदिनम् अध्ययनं करोति, अधीतिनी अस्ति. अतः तस्याः दर्शनं वृद्धैरपि अस्माभिः करणीयम् इति बुद्ध्या ऋषयः सर्वेपि तस्याः समीपं स्वयमेव आगतवन्तः. किमिदं विचित्रम् इति चिन्त्यते चेत् न धर्मवृद्धेषु वयः समीक्ष्यते, धर्मवृद्धेषु वयः न विचार्यते, न चिन्त्यते. सः
ज्ञानवृद्धः भवितुमर्हति, धर्मवृद्धः भवितुमर्हति, अतः अस्माभिः गत्वा तस्याः दर्शनं करणीयम् इति ऋषयः आगत्य दृष्टवन्तः। वाक्यद्वयमस्ति। कृताभिषेकां हुतजातवेदसं त्वगुत्तरासङ्गवतीम् अधीतिनीं तां दिदृक्षवः ऋषयः अभ्युपागमन्। एकं वाक्यं। द्वितीयं वाक्यमस्ति धर्मवृद्धेषु वयः न समीक्ष्यते। द्वितीयं वाक्यं पुनः एकवारम् अन्वयं वदामि। कृताभिषेकां हुतजातवेदसं त्वगुत्तरासङ्गवतीम् अधीतिनीं तां दिदृक्षवः ऋषयः अभ्युपागमन्। धर्मवृद्धेषु वयः न समीक्ष्यते। सर्वे शब्दाः ज्ञाताः? अग्रिमं तर्हि विरोधि सत्त्वोज्झितपूर्वमत्सरम् द्रुमैरभीष्टप्रसवार्चितातिथि नवोटजाभ्यन्तरसंवृतानलम् तपोवनं तच्च बभूव पावनम्। विरोधि सत्त्वोज्झितपूर्वमत्सरं द्रुमैः अभीष्टप्रसवार्चितातिथि नवोटजाभ्यन्तरसंवृतानलं तपोवनं तत् च बभूव पावनं। तद् तपोवनं यत्र पार्वती तपः आचरन्ती आसीत् तत् तपोवनं सर्वमपि पावनमभूत्, अत्यन्तं पवित्रमभवत् पार्वत्याः तपसः कारणतः। सर्वमपि तद् तपोवनं पावनम् अभूत्। तपोवनस्य त्रीणि विशेषणानि दत्तानि सन्ति। कथम् अभवत् तपोवनम् इति चेत् विरोधि सत्त्वोज्झितपूर्वमत्सरम्। केषाञ्चित् प्राणिनां मात्सर्यं भवति, परस्परं द्वेषः। तद् केषाञ्चित् निसर्गादेव। पञ्चतन्त्रम् इदानीम् अत्र दत्तमस्ति किल, पञ्चतन्त्रे तस्य विषये विस्तरेण अस्ति। केषाञ्चित् प्राणिनां मत्सरं शाश्वतिकं, तद् निसर्गादेव। यथा अहिनकुलम् इति वदामः। सर्पाणाम् अनन्तरं तथैव नकुलानां तेषां परस्परं विरोधः नैसर्गिकः। इदानीं कोऽपि आगत्य पीडयति तदा सर्पः नकुलम् उद्दिश्य एवं करोति, तथा नास्ति। मुखं पश्यति चेत् कोपः, अहिनकुलम् इति वदामः। एवं केषाञ्चित् परस्परं नैसर्गिकं मात्सर्यं भवति। यथा गोव्याघ्रादीनाम् इति अत्र लिखितमस्ति। वस्तुतः अस्मिन् अरण्ये पार्वती यत्र तपः आचरन्ती आसीत् तस्मिन् तपोवने विरोधिसत्त्वानि यानि सन्ति। सत्त्वं नाम पशु, विरोधिनः पशवः ये सन्ति ते सर्वेपि उज्झितपूर्वमत्सरं, पूर्वमत्सरं सर्वमपि उज्झितवन्तः, परित्यक्तवन्तः। पूर्वमत्सरः, पूर्वतनकालात् आगतं मात्सर्यं यदस्ति, कोपः यदस्ति, तादृशं कोपं परस्परं त्यक्तवन्तः एव। पार्वती यत्र तपः आचरन्ती आसीत् तस्मिन् तपोवने सिंहः अस्ति, पुरतः कश्चन धेनुः आगच्छति चेदपि परस्परं किमपि न कुरुतः, सिंहः न खादति एव। अतः विरोधि सत्त्वोज्झितपूर्वमत्सरम् अभवत् तद् तपोवनम्। अग्रिमं तु द्रुमैः अभीष्टप्रसवार्चितातिथि। द्रुमाः ये सन्ति, द्रुमाः वृक्षाः, तस्मिन् तपोवने ये वृक्षाः सन्ति ते द्रुमाः अभीष्टप्रसवार्चितातिथि। अभीष्टप्रसवैः, अत्र प्रसवशब्दस्य फलानि इत्यर्थः। जनाः ये आगच्छन्ति ते आगत्य यादृशानि फलानि इच्छन्ति तादृशफलानि ते यच्छन्ति। फलानि दत्वा सत्कुर्वन्ति। अतिथीन् सर्वानपि अपेक्षितफलानि दत्वा सत्कुर्वन्ति। तादृशानि तादृशाः द्रुमाः तस्मिन् वने अभवन्। अतः अभीष्टप्रसवार्चितातिथि तत्तपोवनम्। द्रुमैः नाम वृक्षैः अभीष्टप्रसवार्चितातिथि,
अभीष्टैः प्रसवैः नाम फलैः तदिष्टैः फलैः अतिथयः अर्चिताः भवन्ति स्म। तादृशम् अभीष्टप्रसवार्चितातिथि अर्चिताः अतिथयः यस्मिन् तत् वनं, वनम् इत्यस्य विशेषणम्, अतः अतिथि इत्येव अस्ति, अतिथिः इति नास्ति। अतः अभीष्टप्रसवार्चितातिथि तद् तपोवनम्। तृतीयं विशेषणमस्ति नवोटजाभ्यन्तरसंभृतानलम्। तत्र नवः उटजः निर्मितः। उटजः नाम पार्वत्याः तपः इत्यादि कर्तुं कश्चन उटजः निर्मितः अभवत्, पर्णकुटीरं निर्मितम् अभवत्। तन्मध्ये सर्वत्र मध्ये मध्ये संभृतानलम्, अभ्यन्तरे मध्यभागे अग्निः तत्र सर्वत्र संभृतः, अग्निज्वालाः आसन्। इत्युक्ते अनेके कुटीराः तत्र आसन्, कुटीराणां मध्ये सर्वत्रापि अग्नयः ज्वालिताः आसन्। तादृशं वनं नवोटजाभ्यन्तरसंभृतानलं, संभृतं नाम आरब्धम्, उद्दीप्तः अनलः यत्र भवति तादृशं नवोटजाभ्यन्तरसंभृतानलं तत् तपोवनं सर्वमपि पावनं बभूव, अत्यन्तं पवित्रम् अभवत्, तद् सम्पूर्णं तपोवनम्। अतः तपोवनं पावनं बभूव इत्येव वाक्यम्। कीदृशं तपोवनम् इति चेत् विरोधिसत्त्वोज्झितपूर्वमत्सरं द्रुमैः अभीष्टप्रसवार्चितातिथि नवोटजाभ्यन्तरसंभृतानलं तत् तपोवनं पावनं बभूव। त्रीणि विशेषणानि सन्ति। सर्वे शब्दाः ज्ञाताः वा? पठामः तर्हि। विरोधिसत्त्वोज्झितपूर्वमत्सरं द्रुमैरभीष्टप्रसवार्चितातिथि नवोटजाभ्यन्तरसंभृतानलं तपोवनं तच्च बभूव पावनम्। यदा फलं पूर्वतपः समाधिना न तावता लभ्यममंस्तकाङ्क्षितम् तदानपेक्ष्य स्वशरीरमार्दवम् तपो महत्साचरितुं प्रचक्रमे। यदा फलं पूर्वतपः समाधिना न तावता लभ्यम् अमंस्त काङ्क्षितं तदा अनपेक्ष्य स्वशरीरमार्दवं तपः महत् सा चरितुं प्रचक्रमे। सो कञ्चित् कालम् एवं स्थित्वा सा पार्वती तपः कृतवती, अध्ययनं कृतवती, अभिषेकं कृतवती, होमादिकं कृतवती, सर्वं कृत्वा तपः आचरितवती। तथापि एतस्य पूर्वतपस्समाधिनापि काङ्क्षितं फलं न सिद्ध्यति। इदानीं पूर्वं कृतं तपः यदस्ति तस्य सर्वस्य समाधिना अपि काङ्क्षितं फलं यदस्ति, अपेक्षितं फलं यदस्ति तद् न सिद्ध्यति इति सा अमंस्त ज्ञातवती। यदा सा एवं ज्ञातवती अनेन प्रकारेण तपसः आचरणेनापि मया काङ्क्षितं फलं यदस्ति, काङ्क्षितं किं फलमस्ति? परमेश्वरः प्राप्तव्यः इत्यस्ति, तद् फलं न प्राप्यते इति सा यदा अमंस्त तदा तस्याः इदानीं तपसि परिवर्तनं कृतवती सा। तदर्थं सा तदनन्तरं तदा शरीरमार्दवम् अनपेक्ष्य महत् तपः आचरितुं प्रचक्रमे। सो एतावत्पर्यन्तं यद् कृतमस्ति तद् किमपि न, इतोपि कठिनं तपः करणीयमस्ति। किन्तु तस्याः शरीरं कीदृशमस्ति? पूर्वं वर्णितमस्ति, पुष्पाणां स्पर्शेनापि दूयते तादृशं शरीरं। किन्तु तादृशं शरीरमार्दवमपि सा अनपेक्ष्य नाम अपरिगणय्य तेषां तद्विषये चिन्तनम् अकृत्वा उपेक्षां कृत्वा, उपेक्षा
ಶರೀರಮಾರ್ಧವಂ ಉಪೇಕ್ಷ್ಯ ಸ ಅನಂತರಂ ಮಹತ್ ತಪಃ ಚರಿತುಂ ಮಹತ್ ತಪಃ ಆಚರಣೀಯಂ ಇತಿ ತಾದೃಶಸ್ಯ ತಪಸ ಆಚರಣಂ ಕರ್ತುಂ ಸಾ ಪ್ರಚಕ್ರಮೇ ಆರಬ್ಧವತಿ. ಅತಃ ಅಮಂಸ್ತ ಚಿಂತಿತವತಿ ಮತವತಿ ಇತ್ಯಸ್ತಿ ಕಿಲ ಅಮಂಸ್ತ ಮನ್ಯತೆ ಇತ್ಯಸ್ಯ ಲುಂಗ್ಲಕಾರ ರೂಪಂ ಇತಿ ಮನ್ಯೆ ಅಮಂಸ್ತ ಲುಂಗ್ಲಕಾರ ರೂಪಂ ಮನ್ಯತೆ ಇತ್ಯಸ್ತಿ ಅಮಂಸ್ತ ಇತಿ ರೂಪಂ ಭವತಿ ಚಿಂತಿತವತಿ ಮತವತಿ ಇತಿ ತಾತ್ಪರ್ಯಂ. ತರ್ಹಿ ಯದಾ ಪೂರ್ವತಪಸ್ಸಮಾಧಿನಾ ತಾವತ್ ಫಲಂ ಲಭ್ಯಂ ನ ಅಮಂಸ್ತ ಏತದ್ ಫಲಂ ಲಭ್ಯತೆ ಇತಿ ನ ಚಿಂತಿತವತಿ ಫಲಂ ಲಭ್ಯಮಿತಿ ಯದಾ ಸಾ ನ ಅಮಂಸ್ತ ಜ್ಞಾತವತಿ ಫಲಂ ನ ಲಭ್ಯತೆ ಇತಿ ಜ್ಞಾತವತಿ ನ ಲಭ್ಯಂ ಇತಿ ಯದಾ ಅಮಂಸ್ತ ಜ್ಞಾತವತಿ ತದಾ ಸಾ ಶರೀರಮಾರ್ಧವಂ ಅನಪೇಕ್ಷ್ಯ ಮಹತ್ ತಪಃ ಚರಿತುಂ ಸಾ ಪ್ರಚಕ್ರಮೇ ಆರಬ್ಧವತಿ. ಪುನಃ ಏಕವಾರಂ ಅನ್ವಯಂ ವದಾಮಿ. ಸಾ ಯದಾ ಪೂರ್ವತಪಸ್ಸಮಾಧಿನಾ ತಾವತಾ ತಾವತಾ ಪೂರ್ವತಪಸ್ಸಮಾಧಿನಾ ಕಾಂಕ್ಷಿತಂ ಅಲಭ್ಯಂ ಯದಾ ಅಮಂಸ್ತ ಕಾಂಕ್ಷಿತಂ ನ ಲಭ್ಯಂ ಅಮಂಸ್ತ ತದಾ ಕಾಂಕ್ಷಿತಂ ಫಲಂ ನ ಲಭ್ಯಂ ಇತಿ ಅಮಂಸ್ತ ಕಾಂಕ್ಷಿತಂ ಫಲಂ ನ ಲಭ್ಯಂ ಇತಿ ಯದಾ ಅಮಂಸ್ತ ತದಾ ಸ್ವಶರೀರಮಾರ್ಧವಂ ಅನಪೇಕ್ಷ್ಯ ಮಹತ್ ತಪಃ ಚರಿತುಂ ಸಾ ಪ್ರಚಕ್ರಮೇ ಪ್ರಚಕ್ರಮೇ ಆರಬ್ಧವತಿ ಮಹತ್ ತಪಃ ಕರ್ತುಂ ಸಾ ಆರಬ್ಧವತಿ ತದಾ. ಯದಾ ಫಲಂ ಪೂರ್ವತಪಸ್ಸಮಾಧಿನಾ ನ ತಾವತಾ ಲಭ್ಯಮಮಂಸ್ತ ಕಾಂಕ್ಷಿತಂ ತದಾನಪೇಕ್ಷ್ಯಸ್ವ ಶರೀರಮಾರ್ಧವಂ ತಪೋ ಮಹತ್ಸಾ ಚರಿತುಂ ಪ್ರಚಕ್ರಮೇ ಕ್ಲಮಂ ಯಯೌ ಕಂದುಕಲೀಲಯಾ ಪಿಯಾ ತಯಾ ಮುನೀನಾಂ ಚರಿತಂ ವ್ಯಗಾಹ್ಯತ ಧ್ರುವಂ ವಪುಃ ಕಾಂಚನ ಪದ್ಮ ನಿರ್ಮಿತಂ ಮೃದು ಪ್ರಕೃತ್ಯಾ ಚ ಸಸಾರಮೇವ ಚ ಕ್ಲಮಂ ಯಯೌ ಕಂದುಕಲೀಲಯಾ ಅಪಿ ಯಾ ತಯಾ ಮುನೀನಾಂ ಚರಿತಂ ವ್ಯಗಾಹ್ಯತ ಧ್ರುವಂ ವಪುಃ ಕಾಂಚನ ಪದ್ಮ ನಿರ್ಮಿತಂ ಮೃದು ಪ್ರಕೃತ್ಯಾ ಚ ಸಸಾರಂ ಏವ ಚ. ಪಾರ್ವತ್ಯಾಃ ಶರೀರಂ ಕೀದೃಶಮಿತಿ ಚೇತ್ ಏಕಂ ಉದಾಹರಣಂ ದರ್ಶಿತಮಸ್ತಿ ಪುಷ್ಪಸ್ಪರ್ಶೇನಾಪಿ ದುಃಖಂ ಅನುಭವತಿ ಸ್ಮ ಇತಿ. ದ್ವಿತೀಯಂ ಕೀದೃಶಮಿತಿ ಚೇತ್ ಕದಾಚಿತ್ ಸಾ ಕಂದುಕೇನ ಕ್ರೀಡತಿ ಸ್ಮ ಕಂದುಕಲೀಲಯಾ ಕಂದುಕಕ್ರೀಡಯಾಪಿ ಯಾ ಶ್ರಮಂ ಅನುಭವತಿ ಸ್ಮ ಕ್ಲಮಂ ಅನುಭವತಿ ಸ್ಮ ಕಂದುಕಲೀಲಯಾಪಿ ಯಯಾ ಯಾ ಕ್ಲಮಂ ಯಯೌ ಯಯೌ ಪ್ರಾಪ್ತವತಿ ಕ್ಲಮಂ ಪ್ರಾಪ್ತವತಿ ಶ್ರಮಂ ಪ್ರಾಪ್ತವತಿ ಕೇವಲಂ ಕಂದುಕೇನ ಕೇಲನೇನಾಪಿ ಯಾ ಪಾರ್ವತಿ ಶ್ರಮಂ ಅನುಭೂತವತಿ ಸಾ ಇದಾನೀಂ ಮುನೀನಾಂ ಚರಿತಂ ಅವಗಾಹಿತವತಿ. ಇತ್ಯುಕ್ತೆ ಮುನೀನಾಂ ಚರಿತಂ ಮುನಯಃ ಕುರ್ವಂತಿ ತಪಶ್ಚರಣಂ ಕೆ ಕುರ್ವಂತಿ ಮುನಯಃ ಕುರ್ವಂತಿ ತಾದೃಶಂ ಮುನೀನಾಂ ಚರಿತಂ ತಯಾ ವ್ಯಗಾಹ್ಯತ ತಯಾ ಅವಗಾಹಿತಂ ನಾಮ ಸ್ವೀಕೃತಂ ಇತ್ಯರ್ಥಃ. ಯಥಾ ಮುನಯಃ ತಪಃ ಚರಂತಿ ತೇನೈವ ಪ್ರಕಾರೇಣ ತಪಶ್ಚರಣಂ ಏಷಾ ಅಂಗೀಕೃತವತಿ ಅಸ್ತಿ. ತಯಾ ಪಾರ್ವತ್ಯ ಯಯಾ ಕಂದುಕಲೀಲಯಾ ಅಪಿ ಯಾ ಕ್ಲಮಂ ಯಯೌ ಯಾ ಪಾರ್ವತಿ ತಯಾ ಪಾರ್ವತ್ಯ ಇದಾನೀಂ ಮುನೀನಾಂ ಚರಿತಂ ವ್ಯಗಾಹ್ಯತ ವ್ಯಗಾಹ್ರಿಯತ ನಾಮ ಅನ್ಯಕ್ರಿಯತ ಅಂಗೀಕೃತ ಇತಿ ತಾತ್ಪರ್ಯಂ. ಮುನೀನಾಂ ಚರಿತಂ ಋಷೀಣಾಂ ಚರಿತಂ ನಾಮ ತಪಶ್ಚರಣಂ ತಪಶ್ಚರಣಂ ತಯಾ ಅಂಗೀಕೃತಂ ಅಭವತ್. ಅತಃ ಕವಿಃ ವದತಿ
निश्चयेन तस्याह वपुः तस्याह शरीरं कीदृशमिति चेत् ध्रुवं तस्याह वपुः काञ्चन पद्मनिर्मितं सुवर्ण पद्मनिर्मितमिव तस्याह शरीरं काञ्चन पद्मनिर्मितं तस्याह शरीरमस्ति किन्तु तद् प्रकृत्या मृदु अपि अस्ति प्रकृत्या मृदु अस्ति किन्तु ससारमेव ससारं सारसहितं कठिनमपि अस्ति नाम पार्वत्याः एतावत् मृदु शरीरं तपसः कष्टं सहेत इति प्रश्नः भवति चेत् प्रकृत्या मृदु अपि अस्ति ससारमपि अस्ति ससारं नाम कठिनं सारसहितम् अत्यन्तं कष्टं सोढुमपि शक्नोति तादृशमस्ति तस्याः शरीरं प्रकृत्या मृदु अपि अस्ति किन्तु ससारमपि अस्ति कथमस्ति तस्याः शरीरमिति चेत् काञ्चन पद्मनिर्मितमिव अस्ति काञ्चन पद्मैः निर्मितमिव पद्मम् इति कृत्वा कोमलमस्ति किन्तु तत् पद्मं कीदृशमिति चेत् काञ्चननिर्मितं सुवर्णनिर्मितम् अतः दृढमपि अस्ति अतः तस्याः शरीरं तादृशतपसः वहने समर्थम् आसीत् इति वदति अतः ध्रुवं निश्चयेन तस्याः वपुः कीदृशं वपुः इति चेत् काञ्चन पद्मनिर्मितं वपुः प्रकृत्या मृदु च आसीत् ससारं च आसीत् तस्याः शरीरम् अन्वयः या कन्दुकलीलया अपि क्लमं ययौ तया मुनीनां चरितं व्यगाह्यत अतः ध्रुवं नाम निश्चयेन काञ्चन पद्मनिर्मितं वपुः प्रकृत्या मृदु अपि ससारं च ससारमेव आसीत् इति अन्वयः या कन्दुकलीलया अपि क्लमं ययौ तया पार्वत्या मुनीनां चरितं व्यगाह्यत ध्रुवं काञ्चन पद्मनिर्मितं वपुः प्रकृत्या मृदु ससारमेव च आसीत् इति क्रियापदम् अध्यार्तव्यम् पठामः क्लमं ययौ कन्दुकलीलयापि या तया मुनीनां चरितं व्यगाह्यत ध्रुवं वपुः काञ्चन पद्मनिर्मितं मृदु प्रकृत्या च ससारमेव च कठिनं तपः आचरामि इति निश्चितवती इतोपि कठिनं तपः नाम कीदृशम् इति चेत् शुचौ चतुर्णां ज्वलतां हविर्भुजां शुचिस्मिता मध्यगता सुमध्यमा विजित्य नेत्रप्रतिघातिनीं प्रभाम् अनन्यदृष्टिः सवितारमैक्षत शुचौ चतुर्णां ज्वलतां हविर्भुजां शुचिस्मिता मध्यगता सुमध्यमा विजित्य नेत्रप्रतिघातिनीं प्रभाम् अनन्यदृष्टिः सवितारम् ऐक्षत कथं घोरं तपः कृतवती इति चेत् कालिदासः लिखति सा शुचौ शुचिशब्दस्य ग्रीष्मकालः इत्यर्थः ग्रीष्मकाले शुचौ अन्यः अर्थोऽपि अस्ति स्वच्छता इत्यर्थे शुचिः इत्यर्थः अस्त्येव किन्तु अत्र शुचिशब्दस्य ग्रीष्मः इत्यर्थः ग्रीष्मकाले शुचौ अनन्तरं चतुर्णां ज्वलतां हविर्भुजां मध्यगता सती ग्रीष्मकाले आतपमध्ये चतस्रुषु दिक्षु अग्निः प्रतिष्ठाप्यते तेषाम् अग्नीनां मध्ये एषा तिष्ठति अतः ज्वलतां हविर्भुजां मध्यगता एषा पार्वती पार्वती कीदृशी अस्ति इति चेत् विशेषणद्वयमस्ति या शुचिस्मिता अस्ति यस्याः स्मितम् अत्यन्तं शुचि अस्ति शुचिस्मिता सा विकसितवदना इति कविः लिखति विशदवदना तादृशी
विशदस्मिता सा पार्वती, शुचिस्मिता सुमध्यमा, मध्यमभागः यस्य अतीव सुन्दरः अस्ति तादृशी सुमध्यमा पार्वती, शुचिस्मिता सुमध्यमा सा पार्वती। शुचौ नाम ग्रीष्मकाले चतुर्णामपि हविर्भुजाम् अग्नीनां मध्ये स्थितवती सती। नाम ग्रीष्मकाले केवलं सूर्यस्य आतपे अवस्थानमेव अस्माकं कष्टाय, तन्मध्ये चतस्रुषु दिक्षु अग्निमपि ज्वालयित्वा तन्मध्ये स्थितवती सा अस्ति। कीदृशी सा इति चेत् शुचिस्मिता अस्ति, सुमध्यमा अस्ति, सा च पार्वती। अनन्तरं नेत्रप्रतिघातिनीं प्रभां विजित्य, इदानीम् एवमस्ति चेत् उपरिष्टात् सूर्यस्य प्रभा भवति, इदानीं पार्श्वे विद्यमान परितः अग्नयः सन्ति, अग्नीनां प्रभापि भवति। एषा प्रभा नेत्रप्रतिघातिनी अस्ति, नेत्रयोः प्रतिघातं कुर्वन्ति, दृष्टिमग्रे नेतुमेव न शक्यते, तत्र नेत्रप्रतिघातिनी भवति प्रभा। प्रभा नाम तेजः, सूर्यस्य तेजः अथवा अग्नीनां तेजः यदस्ति तद् नेत्रप्रतिघाती अस्ति। अतः नेत्रप्रतिघातिनीं प्रभां सा तदपि विजित्य, तस्य विषये जयं प्राप्य सा किं कृतवती इति चेत् अनन्यदृष्टिः सती सवितारम् ऐक्षत। एकया दृष्ट्या, अन्यत्र कुत्रापि न पश्यति, अनन्यदृष्ट्या सा कुत्र दृष्टवती इति चेत् सवितारं, सूर्यमेव दृष्टवती अस्ति। अनन्यदृष्टिः भूत्वा, अनन्या दृष्टिः यस्याः सा अनन्यदृष्टिः सा पार्वती सवितारं सूर्यम् ऐक्षत दृष्टवती। नाम तस्याः तपसः कठोरत्वं कीदृशम् आसीत् इति वर्णयति। ग्रीष्म ऋतौ चतस्रुषु दिक्षु अग्निं प्रतिष्ठाप्य प्रज्वाल्य, अनन्तरं सा नेत्रप्रतिघातं तेजः अपि विजित्य अनन्तरं सा एकया दृष्ट्या सूर्यमेव दृष्टवती। शुचौ नाम ग्रीष्मकाले चतुर्णां ज्वलतां हविर्भुजां मध्यगता सती सा शुचिस्मिता सुमध्यमा नेत्रप्रतिघातिनीं प्रभां विजित्य अनन्यदृष्टिः सती सवितारम् ऐक्षत। अन्वयः ज्ञातो वा? सरलः अस्ति, आवश्यकं पुनः एकवारं। शुचौ चतुर्णां ज्वलतां हविर्भुजां मध्यगता शुचिस्मिता सुमध्यमा सा पार्वती नेत्रप्रतिघातिनीं प्रभां विजित्य अनन्यदृष्टिः सती, सती इति अध्याहारः करणीयः, अनन्यदृष्टिः सती सवितारम् ऐक्षत। विजित्य जयं प्राप्य, विजित्य जित्वा इत्युच्यते किल, वि इति उपसर्गः विजित्य इति भवति, जित्वा। पठामः। शुचौ चतुर्णां ज्वलतां हविर्भुजां शुचिस्मिता मध्यगता सुमध्यमा विजित्य नेत्रप्रतिघातिनीं प्रभाम् अनन्यदृष्टिः सवितारमैक्षत। स्वयं विशीर्णद्रुमपर्णवृत्तिता परा हि काष्ठा तपसस्तया पुनः तदप्यपाकीर्णमतः प्रियं वदा वदन्त्यपर्णेति च तां पुराविदः। स्वयं विशीर्णद्रुमपर्णवृत्तिता परा हि काष्ठा तपसः तया पुनः तदपि अपाकीर्णम् अतः प्रियं वदा वदन्ति अपर्णा इति च तां पुराविदः। पार्वत्याः एकैकस्य नाम्नः अपि सार्थक्यं दर्शयन् अस्ति कालिदासः। पार्वती इति किमर्थं नाम आगतं? पर्वतस्य अपत्यं स्त्री पार्वती इति।
उमा इति किमर्थम् आगतम् इति पूर्वमागतमेव अस्ति। इदानीं तस्य अन्यदपि एकं नाम अस्ति, अपर्णा इति नाम अस्ति। किमर्थम् आगतम् इति चेत् स्वयं विशीर्णद्रुमपर्णवृत्तिता। तपसः आरम्भकाले, आरम्भे आहारादिकं न स्वीक्रियते, केवलं कन्दमूलादिकं भक्ष्यते इति उच्यते आरम्भे। अनन्तरं तदपि परित्यज्य केवलं फलाहारः स्वीक्रियते, केवलं फलानि इति। अनन्तरं तदपि परित्यज्य पर्णानि भक्ष्यन्ते। तान्यपि पर्णानि कानि इति चेत् स्वयं विशीर्णद्रुमपर्णवृत्तिता। स्वयं विशीर्णानि, स्वयं पतितानि यानि सन्ति, बलात् आच्छिद्य न स्वीक्रियते, स्वयं पतितानि यानि पर्णानि सन्ति, स्वयं विशीर्णद्रुमपर्णानि यानि सन्ति, तदेव वृत्तिता। वृत्तिः नाम आहारः। आहाररूपेण किं सेवते इति चेत् स्वयं पतितानि वृक्षपर्णानि यानि सन्ति तानि एव स्वीकुर्वती आसीत्। तस्याः आहारः वृत्तिता। आहारत्वं किमासीत् इति चेत् स्वयं पतितानि पर्णानि एव आहाररूपेण स्वीकुर्वती आसीत् आरम्भे। अनन्तरं च पराहि काष्ठा तपसः तया, तपसः परां काष्ठां सा प्राप्तवती। पराकाष्ठा नाम अन्ते इति गमनम् इत्युक्ते पराकाष्ठा, पाण्डित्यस्य पराकाष्ठा इत्युच्यते। तथा पराकाष्ठा इत्युक्ते तपसः अन्तिमभागं प्राप्तवती इव, पराकाष्ठा तया प्राप्ता इव। अनन्तरं पुनः तदपि अपाकीर्णम् अतः, अतः नाम अनन्तरं, तदनन्तरं तदपि अपाकीर्णं परित्यक्तं। कञ्चित् कालं किं खादति स्म इति चेत् पर्णानि। कानि पर्णानि इति चेत् वृक्षतः स्वयमेव पतितानि पर्णानि गृहीत्वा खादति स्म, अतः तानि अपि त्यक्तवती अनन्तरकाले। अतः तदपि अपाकीर्णम्। अतः जनाः सर्वेपि तां किमिति उक्तवन्तः इति चेत् अपर्णा इत्युक्तवन्तः। या पर्णमपि न सेवते, पर्णाहारमपि या न स्वीकरोति सा उच्यते अपर्णा। अतः तस्मात् कारणात् तदनन्तरं ताम् अपर्णा इति जनाः उक्तवन्तः। अतः प्रियं वदाय तां पुराविदः नाम पुराणाः, पुरातनाः सर्वेपि ताम् अपर्णा इति वदन्ति। या पर्णमपि न सेवते सा अपर्णा। पर्णसेवनं, पर्णमात्रसेवनम् इत्युक्ते सामान्यं न, अन्यत् किमपि न सेव्यते, केवलं पर्णमेव सेव्यते आहाररूपेण इत्युक्ते सामान्यं न, तदपि त्यक्तवती इति कारणतः। पर्णमात्रसेवनमपि या परित्यक्तवती सा उच्यते अपर्णा इति कथ्यते। अतः पार्वत्याः अपर्णा इति किमर्थं नाम इति चेत् या तपसः काले पर्णमात्रसेवनमपि परित्यक्तवती अस्ति, तादृशी। अतः तां पुराभिदः अपर्णा इति वदन्ति। अत्र पुनः अन्वयः, स्वयं विशीर्णद्रुमवृत्तिता या अस्ति सा एव तपसः पराकाष्ठा। स्वयं विशीर्णद्रुमपर्णवृत्तिता तपसः पराकाष्ठा। तया पुनः तदपि अपाकीर्णं, तया पुनः तदपि परित्यक्तं, दूरीकृतम् अभवत्। अनन्तरं प्रियं वदासा, प्रियभाषिणी, प्रियं वदति, प्रियं वदा इति तस्याः नाम। प्रियं वदा अन्यत्र कुत्रापि स्मर्यते वा भवतीभिः? अभिज्ञानशाकुन्तले एका सखी अस्ति, शकुन्तलायाः सखी एका प्रियं वदा, अन्या अनसूया। इदानीं प्रियं वदा एषा पार्वती तां पुराविदः नाम पुराणज्ञाः, पुरातनाः ऋषयः सर्वेपि ताम् अपर्णा इति वदन्ति। वदन्ति अपर्णेति च तां पुराविदः। तां पार्वतीं पुराविदः सर्वेपि अपर्णा इति वदन्ति। पुनः अन्वयः, स्वयं विशीर्णद्रुमपर्णवृत्तिता हि तपसः पराकाष्ठा। तया पुनः तदपि अपाकीर्णम्। अतः प्रियं वदा सा तां पुराविदः अपर्णा इति वदन्ति। ज्ञातम्? स्वयं विशीर्णद्रुमपर्णवृत्तिता परा हि काष्ठा तपसस्तया पुनः तदप्यपाकीर्णमतः प्रियं वदा
वदन्त्यपर्णेति च तां पुराविदः। पुनः एकं श्लोकम् उक्त्वा उपसंहारं करोमि इदानीम्। अनन्तरं मृणालिकापेलवमेवमादिभिः व्रतैः स्वमङ्गं ग्लपयन्त्यहर्निशम् तपश्शरीरैः कठिनैरुपार्जितं तपस्विनां दूरमधश्चकारसा। मृणालिकापेलवम् एवमादिभिः व्रतैः स्वम् अंगं ग्लपयन्ती अहर्निशं तपः शरीरैः कठिनैः उपार्जितं तपस्विनां दूरम् अधः चकार सा। एवमादिभिः व्रतैः एतद् एकं दर्शितमस्ति। किमिति चेत् अग्निनां मध्ये स्थित्वा सूर्यं पश्यन्ति इति एकं दर्शितमस्ति, द्वितीयं केवलं पर्णाहारं सेवते स्म तदपि त्यक्तवती इति। एवमादिभिः इत्येतादृशैः एतत्सदृशैः एवमादिभिः बहुभिः व्रतैः सा स्वस्य अंगं कीदृशम् अंगम् इति चेत् मृणालिकापेलवं मृणालिकावत् अत्यन्तं कोमलं। मृणालं कमलमस्ति तस्य नालं मृणालिका इति कथ्यते, तद्वत् पेलवं मृणालिकावत् कोमलं। मृणालिकापेलवं स्वकीयम् अंगम् अहर्निशं ग्लपयन्ति, दिनेपि रात्रौ अपि, अहनि अपि निशि अपि। अतः अहर्निशं ग्लपयन्ति पीडयन्ति, ग्लपयति पीडयति शोषयति, ग्लपयन्ति सा। अनन्तरं कठिनैः शरीरैः उपार्जितां तपस्विनां तपः अपि दूरम् अधश्चकार। अन्ये ऋषयः कठिनानि तपांसि आचर्य। कीदृशैः शरीरैः इति चेत् तपस्विनां शरीराणि इत्युक्ते कठिनानि शरीराणि भवन्ति। अन्ये तपस्विनः स्वकीयैः कठिनैः शरीरैः तपसा यत् प्राप्नुवन्ति तादृशं फलमपि सा अधश्चकार। तपस्विनां तपः अस्ति किल, महत् इति वदन्ति, तद् किमपि न, तद् अधः इत्युक्ते तदपि अतिशयितवती सा। तपस्विनां तपः यदस्ति तदपि तपस्विनः यत् कुर्वन्ति कठिनैः शरीरैः तपस्विनाम् उपार्जितं तपः यदस्ति तदपि सा दूरम् अधः चकार, अधः कृतवती। नाम अन्ये तपस्विनः स्वकठिनशरीरेण महत् तपः यत् कृतवन्तः सन्ति तादृशं तपः अपि सा अधः कृतवती, तिरस्कृतवती। नाम ततोपि अधिशयितं तपः एषा कृतवती इति तात्पर्यम्। अतः अन्वयः एवम् एवमादिभिः व्रतैः मृणालिकापेलवं स्वम् अंगम् अहर्निशं ग्लपयन्ति सा पार्वती कठिनैः शरीरैः तपस्विनाम् उपार्जितं तपः यदस्ति तत् दूरम् अधः चकार। तादृशं तपः अस्ति किल, तपस्विभिः प्राप्तं तपः तद् दूरीकृतवती, अधः कृतवती, तिरस्कृतवती। नाम एतस्याः तपः ततोपि कठिनतरम् आसीत् इति तात्पर्यम्। तपः कृतवती। किञ्चित् संशयः अस्ति वा? कठिनैः इति शरीरस्य विशेषणं। कठिनैः शरीरैः तपस्विनाम् उपार्जितं तपः यदस्ति, तपस्विनां नाम तपस्विभिः इत्यर्थः। तपस्विभिः उपार्जितं तपः यदस्ति तत् दूरम् अधः चकार। तद् दूरीकृतवती, अधः कृतवती, तिरस्कृतवती। नाम ततोपि अधिकं कठोरं तपः कृतवती इति तात्पर्यम्। पठामः एकवारं। मृणालिकापेलवमेवमादिभिः व्रतैः स्वमङ्गं ग्लपयन्त्यहर्निशम् तपश्शरीरैः कठिनैरुपार्जितं तपस्विनां दूरमधश्चकार सा।
तपः फलं सिद्ध्यति परमेश्वरः आगमिष्यति एव किन्तु अग्रिमसत्रे आगमिष्यति सः इदानीं चकार कृतवान् कृतवान् कृतवती चकार अधश्चकार अधः कृतवती मृणालिका मृणालं नाम कमलम् अस्ति किल तदेव मृणालम् इति कथ्यते तस्य दण्डः मृणालिका इति कथ्यते तद्वद् कोमलं मृणालिका पेलवम् न श्रुतं भगिनि किं सा किं वदन्ती अस्ति भगिनि अष्टमश्लोकः वा अष्टमः श्लोकः कस्य अध्यायस्य पञ्चमसर्गस्य अष्टमश्लोकः वा विमुच्यसारहार्यं विमुच्यसाहारमहार्यनिश्चय तदेव अहं पूर्णतः न उक्तवान् किञ्चित् तत्र एकस्य श्लोकस्य अर्थकथने किञ्चित् क्लेशः अस्ति अतः न उक्तवान् अतः तावन्तमेव अर्थं गृह्णीमः सा हारं परित्यक्तवती अनन्तरं काषाय वस्त्रं धृतवती तावन्तम् अर्थं गृहीतवन्तः इदानीं पेलवं कोमलं कोमलम् अधश्चकार अधः कृतवती नाम तिरस्कृतवती ततोपि अतिशयिता अभवत् इति तात्पर्यम्